Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare. Nane. Yes. Hare Krishna. Hare Krishna. Hare Krishna Mataji, இந்த மாதிரி ஓபன் பண்ணதுக்கு அப்புறம் எப்படி கம்ப்யூட்டர்ல சேவ் பண்ணிக்கிறது? சேவ் தான் இப்ப நான் ரெக்கார்டிங்ல போட்டிருக்கேனே மாதாஜி, வேற என்ன சேவ் சொல்றேன்? நீங்க போட்டிருக்கீங்க, அதுல ஓபன் ஆயிடுது, இப்ப ஓபன் ஆயிடுது. அதை எடுத்து நம்ம கம்ப்யூட்டர்ல சேவ் பண்ணி வச்சுட்டு போனா படிக்கணும்ல? சொல்றேன், இப்ப லைவ் போட்டாங்க மாதாஜி. நான் லைவ் போயிடுது, போயிட்டு நான் உங்களுக்கு எக்ஸ்பிளைன் பண்றேன் அப்புறம். ஹரே கிருஷ்ணா. हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिका कान्ता राधाकान्त नमोऽस्तु ते। तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। कुङ्कुमाक्त काञ्चनाब्ज गर्वहारि गौरभा पीतनाञ्चिताब्ज गन्धकीर्ति सौरभा बल्लवेश सोनु सर्ववाञ्छितार्थ साधिका मह्यमात्मपाद पद्मदास्य दास्तु राधिका। Please let me serve at your lotus feet Shri Radhika. कौरविन्द कान्ति निन्दि चित्रपत्त शातिका कृष्णमत्त भृङ्ग केलि फुल्ल पुष्प वाटिका कृष्ण नित्य सङ्गमात पद्मबन्धु राधिका मह्यमात्मपाद पद्मदास्य दासु राधिका। Please let me serve at your lotus feet Shri Radhika. सौकुमार्य सृष्ट पल्लवालि कीर्ति निग्रह चन्द्र चन्दनोत्पलेन्दु सेव्य शीत विग्रह स्वाभिमर्श वल्लभीश कामतापबाधिका मह्यमात्मपाद पद्मदास्य दासु राधिका। Please let me serve at your lotus feet Shri Radhika. विश्ववन्द्य यौवताभिवन्दिता पिया रमा रूपनव्य यौवनादि सम्पदा नयत्समा शीलहार्दलीलया च या शीलहार्दलीलया च सायतोऽस्ति नादिका मह्यमात्मपाद पद्मदास्य दास्तु राधिका। Please let me serve at your lotus feet Shri Radhika. रासलास्य गीत नर्म सत्कलालि पण्डिता प्रेम रम्य रूप वेश सद्गुणालि मण्डिता विश्वनव्य गोपियोषित तप्प तप्पा विश्वनव्य गोपयोषिदालितोऽपि याधिका मह्यमात्मपाद पद्मदास्य दास्तु राधिका। Please let me serve at your lotus feet Shri Radhika. नित्य नव्य रूप केलि कृष्ण भाव संपदा कृष्ण राग बन्ध गोप यौवतेषु कंपदा कृष्ण रूप वेश केलि लग्न सत्समाधिका मह्यमात्मपाद पद्मदास्य दास्तु राधिका। Please let me serve at your lotus feet Shri Radhika. स्वेदकम्पकण्टकाश्रुगद्गदादि सञ्चिता मर्ष हर्ष वामतादि भावभूषणाञ्चिता कृष्ण नेत्रतोषि रत्नमण्डनालिदादिका मह्यमात्मपाद पद्मदास्य दास्तु राधिका। Please let me serve at your lotus feet Shri Radhika. याक्षनार्द कृष्ण विप्रयोग सन्ततोदिता नैकदैन्य चापलादि भाव वृन्द मोदिता यत्नलब्ध कृष्ण सङ्ग निर्गता किलाधिका मह्यमात्मपाद पद्मदास्य दास्तु राधिका। Please let me serve at your lotus feet Shri Radhika. अष्टकेन यस्वनेन नौति कृष्णवल्लभां दर्शनेऽपि शैलजादियोषिदालि दुर्लभां कृष्णसङ्गनन्दितात्मदास्य सीधुभाजनं तं करोति नन्दितालि सञ्चयाशु साजनं मह्यमात्मपाद पद्मदास्य दास्तु राधिका। Please let me serve at your lotus feet Shri Radhika. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Please let me serve at your lotus feet, Sri Radhika.